संस्कृत एंटायर दशमः पाठः वृक्षास्त्वां बोधयन्ति। विद्याध्ययनानन्तरं कश्चित् शिष्यः गुरुम् उपगम्य जीवने कथं वर्तितव्यम् इति पृच्छति। आचार्यः: भो माधव, किमर्थं म्लानमुखः सचिन्तः दृश्यसे? माधव: आचार्य, सम्यकाह भवान्। समाप्ते अपि विद्याभ्यासे अशान्तं मे मनः। यद् वेदितव्यं तद् ज्ञातं, तथापि अपूर्णम् इव आत्मानं मन्ये। आचार्यः: सत्यमुक्तं त्वया। पुस्तकस्था विद्या तु अधीता, अधुना तद् उपयोगविषये चिन्तनीयम्। अन्येन केनापि उपदिष्टः त्वं जीवनरहस्यं ज्ञातुं शक्नोषि। माधवः: भवतः अपि विद्वत्तरः कः नाम स्यात्? आचार्य: मा एवं विशङ्क्य, अहं तु पादमात्रं ज्ञानमेव दत्तवान्। त्रिपादं यद् अवशिष्टं तद् अन्यतः ग्रहीतुम् अर्हसि। पश्य गत्वा वनस्थलीं, वृक्षाः त्वां बोधयन्ति। माधव: भवता यदा शठं प्रति शाठ्यं पाठः पाठितः तदा यद् उक्तं स्मरामि अहम् अधुना। जीवने अत्यन्तं सरलैः न भाव्यम्, यतो हि वने सरलाः वृक्षाः छिद्यन्ते, किन्तु कुब्जाः पादपाः कुठाराघातविनिर्मुक्ताः तिष्ठन्ति। तथा एव मनुजैः अपि प्रसंगानुसारेण सरलता अथवा वक्रता अंगीकर्तव्या इति। आचार्य: जीवनधारणार्थम् आवश्यकं प्रथमम् अंगम् इदम्। अन्यतपि ज्ञातव्यं यत् वृक्षाः सत्पुरुषाः इव स्वयम् आतपे स्थित्वा अन्येषां छायां कुर्वन्ति। परेभ्यः एव पत्र पुष्प फलादीनि यच्छन्ति। परार्थहिते रताः वृक्षाः गच्छता कालेन त्वां जीवनसारं शिक्षयन्ति। वृक्षानुसारिणां लोकहितदक्षाणां पुरुषाणां चरित्राणि पठित्वा मासानन्तरं पुनः आगच्छ। मासानन्तरं माधव आचार्यम् उपगच्छति। माधव: भो गुरुवर, प्रणमामि अहम्। आचार्य: वत्स, विलसति अपूर्वा भातव मुखे। बोधितः खलु त्वं वृक्षैः सत्पुरुषैः च? माधव: आचार्य, स्थाणुवत् तिष्ठन्तः पादपाः मां किं बोधयेयुः इति न्यक्कृताः मया प्रथमम्। विज्ञातम् इदानीं यत् लतावृक्षाः न केवलम् अस्माकं बान्धवाः अपि तु शिक्षकाः अपि। मानापमानौ अविगणय्य जीवने कथं वर्तितव्यं, यावत् शक्यं लोकहितं कथं करणीयम् इत्यादि विषयेषु वृक्षाः अध्यापकाः एव। आचार्य सहर्षं: सत्यं, वृक्षाः न स्थाणवः अपि तु अस्मादृशाः। अहस्ता अपि शाखाहस्तैः फलपुष्पादिकं यच्छन्ति ते। अपादाः अपि दूरगामीभिः मूलैः भूमिं धारयन्ति, जलसञ्चयं च कुर्वन्ति। तथा एव अमुखाः अपि बोधयन्ति ते। छात्रावासे यत् यद् अधीतं तस्य तस्य प्रयोगावसरः लब्धः त्वया। गतमासे किं कृतं, किं पठितं तत् विस्तरेण ब्रूहि। माधव: गुरो, भवतादिष्टः अहं द्वितीये एव दिने मारुति चित्तम्पल्ली महोदयानां पुस्तकानि पठितवान्। तेषां पुस्तकेषु संस्कृतश्लोकाः अत्र तत्र विकीर्णाः। एवं संस्कृतज्ञानं पर्यावरणरक्षणे उपयुक्तम् इति मन्ये। आचार्य: सम्यक् उक्तम्। अस्माकं भारतदेशः कृषिप्रधानः। प्राचीने भारते कृषिविषयकाः अपि ग्रन्थाः संस्कृते आसन्। संस्कृतज्ञः एतादृशानां ग्रन्थानां परिशीलनं कृत्वा सर्वकाराय च तत्सर्वं विज्ञाप्य सानुदानं प्रकल्पं स्वीकृत्य जीवनयापनं कर्तुं प्रभवति। माधव: आचार्य, मया तु चिन्तितं संस्कृतं पठित्वा केवलम् अध्ययनम् एव कर्तुं शक्यते, द्वितीया गतिः एव नास्ति इति। आचार्य: अलं चिन्तय। संस्कृतज्ञानेन विविधक्षेत्रेषु स्वप्रभावं दर्शयिष्यसि त्वं। मृगपक्षीशास्त्रं ज्ञात्वा प्राणिनिरीक्षकः अथवा पक्षिनिरीक्षकः अपि भविष्यसि। माधव: आचार्य, पशुखगयोः अपि वृक्षाणां प्रभावः बलवत्तरः प्रतिभाति मे, यतो हि तैः एव जीवनरहस्यं ज्ञातं मया। जीव जीवय च इति तेषां सन्देशः अपि अनुसर्तव्यः। आचार्य:
साधु वत्स साधु, यावत् शक्यं द्रष्टव्यं पश्य, श्रोतव्यं शृणु, मन्तव्यं मन्यस्व, सफली भवतु ते जीवनम्।